मधुस्नानं सर्वयामि भगवते श्रीमहाकाली महालक्ष्मी महासवितृणाम्बा नवदुर्गा दिव्यै नमः शर्करासनां शुद्धलयो शुद्धलेन स्नानं शर्करासनानां विशिषारसमुता शर्कराकुटिकारिका मलापहारिणीनाथं प्रतिदानम् शर्करासनानां शर्करासनानां पुनः शुद्धलेन स्नानं आचमनीयं जलं समर्पयामि पञ्चामृतेन पञ्चनद्योः सरस्वतीमवीन्द्रसरोवरः भवत्सरितमिलितपञ्चामृतेन स्नानं समर्पयामि बोलो जगदम्बा माता को जय जय हो दुर्गा भवानी को जय जय हो पुनः चन्दनजलं तांगन्धर्वं द्रष्टा सरस्वती वामोखदे सोमो राजा विद्वान् लक्ष्मणं तत कन्धोदकेन स्नानं गन्धोदकेन स्नानं पुनः शुद्धजलेन स्नानं शुद्धजलेन स्नानं आचमनीयं जलं समर्पयामि कपूरजल हरि ओं त्र्यम्बकं यजामि वृष्टिवर्धनं उर्वा गुलाबजल उर्वारुकमेव धरान्तरक्षणदाता शुद्धजलेन स्नानं आचमनीयं जलं समर्पयामि एउटाले घण्टी बजाएन अर्कोले भगवतीमाथि शीतल लगाएर नै फुल्ले ओम हरि ओम ओम सर्वे वैदेवा देवी मवतः भोगाशुकं तं हरिः सा प्रवेक्तवहं ब्रह्मस्वरूपिणीं महाभक्तिगुरुशापनं जगत्सुन्यं चासुन्यं च अहमानन्दानन्दोऽहं ज्ञानज्ञानं ब्रह्मब्रह्मनिवेदितव्यं तं भूतान्यपञ्चभूतानि अहमखिलं जगत् इदमवेदमहं द्वितीयमित्यहमजाहमजाहमदश्चोर्धं प्रतिवेश्याहं अहं रुद्रे वीरवशिष्ठरामहादित्येव सुदेवैः अहं मित्रावरणो हरिर्मे ऐन्द्राय महर्षिणो अहो अहं गोमृतां कुशलं ब्रह्मगं ददामि ಶಿವಾಯ ಸತತಂ ನಮಃ नमः प्रकृतिवक्त्राय नियतः मनसां नवनिवर्णां दोषा गलन्तं वैरोचनं कर्मफलेषु ज्येष्ठां दुर्गां देवीं शरणं प्रविद्यामहे शिवरान्नासैत्रैते नमः देवीं वाचमधियन्तदेवास्तां स्वरूपाहवदन्ति कारमन्त्रीमर्जं गुहाणा निरर्वागस्मानुपसृष्टिकैरु कालातं ब्रह्मस्तोतां दर्शनं सुनवादराम् मातरं सरस्वतीं दक्षिभिहितरं नमामः पावनां शिवां महालक्ष्मीमहि सर्वशक्तिभिः तन्नो देवी प्रदयात् अतिर्ह्यधनिशं दक्षिभिहिता तवोतां देवानुजायन्ता वक्त्रामृतन्धवः कामयोनिः वला वक्त्रवाणिर्गुहासा महाकरिष्वा भवीन्द्रः मनर्गुहा सरामय्या पुरुषैश्चाकुलिसमादादिद्योम ಯಶಾಸ್ತ್ರೀಯಶಾಸ್ತ್ರಮಹಿನಿ ವಾಸಂತಿ ಸರ್ವಾಣಿ ವರಾ ಯಶಾಸ್ತ್ರೀ ಮಹಾವಿದ್ಯಾ ಇವಂ ವೇದ ಸ ಸ್ವತಂತ್ರವತಿ ದೇವ ಅನಸ್ತಿ ಅಸ್ತು ಭಗವತಿ ಮಾತೃ ಸಂಗ್ರಾಹಿ ಸರ್ವದ ಶೈಶಾಷ್ಟೌ ವಸವ ಶೈಶಿಕಾ ದಶ ಮುದ್ರಾ ಶೈಶಾ ದಾಶಾ ಶೈಶಾ ವಿಶ್ವದೇವ ಸಂವಾಸ ಮಾತ ಸ್ವಾಸೋ ವಾಶೋ ಜೈಶಾ ಯ
ಜಾಯಂತಿ ಪರಮಾನಂದ ಮಯ ಜ್ಞಾನಾಂಗುರಾಶಯ ಮಯ ಸಂಸ್ಕೃತ ಸ್ವಯಂ ಪತ್ರ ಸಂಯಂ ಶ್ರೀಯೋ ಭಾವ ಸ್ವತ್ರ ಸ್ವಯಂ ಕಷ್ಟಾ ನಾರಾಯಣ.
नमामि त्वं महादेवीं महामयविनाशिनीं महादुर्गप्रसवनीं महाकारुण्यरूपिणीं यस्याः सर्वं ब्रह्मादयो न जानन्तसाधिक्षति अज्ञेया यस्यान्तमप्यति तस्मात् उच्यते अनन्ता यस्या लक्ष्यमपलक्ष्यते तस्मात् उच्यते अलक्ष्या यस्या जननमपलभ्यते तस्मात् उच्यते अजा एकैव सर्वप्रतिच्यते तस्मात् उच्यते एका एकैव स्वरूपिणी तस्मात् उच्यते नैका अदेवच्यते अज्ञानन्तालक्ष्याज्जायका अनैकेति मन्त्रानमधिकारी सौदानां ज्ञानरूपिणी ज्ञानानां जनमयादीतां सन्न्यानं यस्या परपरं नास्तिः तां दुर्गां दुर्गमं देवीं दुराचारविघातिनीं नमामि भावयितोऽहं संसारानवतारिणीम् इदमदव शीर्षमयोधी देशवञ्चा सर्वशीर्षं सफलमामोदि इदमदव शीर्षम् अज्ञात्वा युवर्चां स्थापयति तदलक्ष्यम् प्रजप्त्वापि स्वर्गा सिद्धं न विन्दति अष्टोत्तरं दास्य पुरस्तरीयाभिहेतः महादुर्गाणि महादुर्गाणि तरति महाधिकर्जातः चायनधियानशैरि प्रातरधियानो रात्रिकृतं बाबुनाशैरि सायङ्कालभवति निशिति सूर्यसङ्ख्यायं प्रादाक्षिभवति नूतनायं प्रतिमायं यथा देवतां सानिधं देवताः सानिधं भवति प्राणप्रतिष्ठायं यथा प्राणानां प्रतिष्ठा भवति भवमस्मिन्यां महादीवसंयोजा महामृतं करोति स महामृतं करोति ऐं विदौ इत्युपनिषत् ॐ हरि ॐ देवद्वारीन्द्रं सङ्घादिवृषमर्दिनाणि च नीवता वार्वाणां वशूनि वसुधेशविन्दुजय ॐ सुशान्तिर्भवतु गङ्गाजलिनवला समृद्धिम्।